श्रीपट्टालम्म देवि अष्टस्तोत्रा परानन्दाकरं ब्रह्मा निर्वाणापदलालितं दादौ ब्रह्मवरानने पञ्चरसग निष्प्रपञ्चः कृपामयी कामरूपी कामरूपा कामक्रोध पार्वती प्रेमनिकरो विधिदेवाधिपूजिता विधातृवरदो वेद्या वेदो वेद पद्ममालः पद्ममाला श्रीदेवो देवरक्षिणी असितोऽप्यसिता चैव आह्लादो देवमातृका प्रतिकेशो विशाला च निरालोको निरीन्द्रिया प्रेतबीजस्वरूपश्च प्रेतालङ्कारभूषिता ेहः प्रेम हन्त्री प्रेम हरीन्द्रो हरिणेक्षणा कालेशः कालीकेशानी कौलिकेशश्च काकिनी प्रतिष्ठासु निवृत्तादि समाधिपलसाधिनी वसुसिद्धिप्रदायकः गणसन्मानवसुसिद्धिप्रदायकः फेत्कारी फलसिद्धिस्वरूपिणी वराङ्गना कोटिकोटि कराम्बोजनि सेविता पवनेशश्चानिलस्ता परमात्मा निनान्तरा वायुपूरककारी च वायुकुम्भकवर्धिनी प्रेतासनसमासीनो मेरुकुञ्जनिवासिनी मणिमन्दिरमध्यस्थो मणिपीठनिवासिनी प्रसन्नहृदयाम्बोजः प्रसन्नहृदयाम्बुजा प्रसन्नवरदानाड्यः प्रसन्नवरदायिनी प्रभाकरफलोदयः परमसूक्ष्मपुरप्रिया प्रभातरविरश्मिगः प्रथमभानुशोभान्विता प्रचण्डरिपुमन्मतः रिपुमन्मतः प्रचलितेन्तु देहोद्गतः प्रभापटलपाटलः प्रचयधर्मपुञ्जाचितः प्रेमाह्लादरसेनैव दुर्लभं तत्प्रकाशितं येन विज्ञातमात्रेण भवेद्ब्रीभैरवेश्वरः पठनाद्योगसिद्धिः स्याद्घरग्रन्थिभेदो दिने दिने योगज्ञानप्रसिद्धिः स्याद्योगः स्यादेकचित्ततः प्रपठेद्योगसिद्ध्यर्थं भावकः परमप्रियः शून्यागारे भूमिगर्त मण्डपे शून्यदेशके इति श्रीशान्तमहर्षिविरचित श्री श्रीपटालम्मदेवी अष्टस्तोत्रसम्पूर्णम्